ब्रह्मसूत्रभाष्ये प्रथमाध्याये तृतीयाध्याये प्रथममधिकरणं तदन्तरप्रतिपत्त्यधिकरणम् इदम् अधिकरणमधिकृत्य अद्य अहं वाक्यार्थं प्रस्तौतुमिच्छामि। विषयस्तावत् वेत्थयता पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति छान्दोग्यश्रुतिः। संदर्भ श्वेतकेतुः पाञ्चालराजसभां गतः। तत्र पाञ्चालराजा पृच्छति वेत्थयता पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति। उत्तरमजानन् श्वेतकेतुः स्वपितरं पृच्छति तस्य उत्तरं किमिति। सः पुत्रेण सह पुनः राजसभाम् आगत्य तत्र राजानं पृच्छति तस्य प्रश्नस्य उत्तरं किमिति। तदानीं सः राजा द्युपर्जन्य पृथिवी पुरुषयोषित्सु पञ्चसु अग्निषु श्रद्धा सोम वृष्टि अन्न रेतोरूपाः पञ्च आहुतिः प्रदर्श्य इति तु पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति उत्तरं वदति। अत्र प्रश्नस्तावत् जीवः मरणानन्तरं किं देहान्तरारम्भकैः भूतसूक्ष्मैः सम्परिष्वक्तः एव गच्छति उत न इति। तत्र अयं पूर्वपक्षः भूतमात्राः सर्वत्र सुलभाः, अतः शरीरमारब्धुं तासां लोकान्तरं प्रति नयनं निष्प्रयोजकं स्यात्। अतः जीवः असम्परिष्वक्तः एव गच्छति इति। तत्र सिद्धान्तम् अनेन सूत्रेण उच्यते तदन्तरप्रतिपत्तौ ब्रह्मति सम्परिष्वक्तः प्रश्ननिरूपणाभ्याम् इति। तदन्तरप्रतिपत्तौ देहान्तरप्राप्तौ ब्रह्मति सम्परिष्वक्तः जीवः भूतसूक्ष्मैः सम्परिष्वक्तः एव गच्छति। किमर्थम् एवमुच्यते इति चेत् प्रश्ननिरूपणाभ्यां प्रश्नोत्तराभ्याम्। प्रश्नस्तावत् पूर्वोक्तरीत्या वेत्थयता पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति। उत्तरम् इति तु पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति। अत्र अधुना पूर्वपक्षः यथा तृणजलायुकाः इत्यादि श्रुत्या जीवः तृणजलूका यथा देहान्तरगमनसमये अपरं देहं प्राप्यैव पूर्वदेहं तृणान्तरं तृणजलूका यथा तृणान्तरप्राप्तिसमये पूर्वं तृणम् अपरित्यक्त्वैव तृणं प्राप्य अनन्तरं त्यजति, तथैव जीवोऽपि देहान्तरं प्राप्यैव पूर्वदेहं त्यजति इति अस्याः श्रुतेः अर्थः। अनेन किं प्राप्यते? तत्र देहान्तर आरम्भकाणां भूतसूक्ष्माणाम् अपेक्षा नास्ति, तेषां नयनस्य अपेक्षा नास्ति इति। अतः अधुना श्रुतिविरोधः स्यात् किल इति चेत् श्रुतिविरोधः भवति इति।
देहान्तरप्राप्तौ भूतसूक्ष्माणाम् अपेक्षा नास्ति। तत्र दृष्टान्तः दर्शते खलु, दृष्टान्तस्य अनेन सम्बन्धः दृष्टान्तबलेन एतत् सिद्ध्यति वा? जीवः तृणजलूकः पूर्वतृणम् अपरित्यज्यैव उत्तरशरीरं प्राप्नोति। तथैव पूर्वदेहम् अपरित्यक्त्वा उत्तरदेहं प्राप्य पुनः पूर्वदेहं त्यजति। इत्युक्ते उभयम् एकदा एव भवति इति अत्र। इदानीं पूर्वदेहम् अपरित्यज्य उत्तरदेहं प्राप्नोति इत्यतः भूतसूक्ष्माणां नयनं नापेक्षितम्। सर्वं मरणकाले तर्हि तस्य अनुभवः भवेत् खलु। इदानीं तृणजलुकमिति यदुक्तं तस्य अनुभवः भवति। पूर्वस्मिन् तृणे तिष्ठति तत्र स्थित्वैव द्वितीयं तृणान्तरं प्रति गच्छति। गच्छामि इति अनुभवः भवति तस्य। तथा अस्य अनुभवः अस्ति वा? मरणकाले चेत् सः जीवति मरणोत्तरं वा? यदा मरणसमयः सन्निहितः तदानीं सः सर्वं पश्यति। गरुडपुराणे न पश्यति इति अन्यत्, देहान्तरप्राप्तिः अन्या। देहान्तरप्राप्तिं सः अनुभवति वा? तादृशोऽपि अनुभवः बहुनाम्। इदानीं सः अनुभवति चेत् वक्तुं शक्नोति वा? तदेव वक्तुं न शक्नोति। आगत्य पुनः अग्रिमदेहान्तरदेहप्राप्तौ यत् कर्म तत्र अपेक्षितमस्ति तत् उद्बुद्धं भवति इति तु अस्ति। तदेव सन्दर्भे तु तत् स्मरति सः। तादृशं भवति। तस्य तादृशसङ्कल्पः अस्ति इत्यतः तत्र देहान्तरप्राप्तिः अनुमीयते। तदेव उच्यते। अस्याः श्रुतेः अर्थः एवमेव। इत्युक्ते कर्मायत्त देहं देवोऽहम् इत्यादि भावनया सः प्राप्नोति इत्येव अनया श्रुत्या बोध्यते इति उच्यते, न तु पूर्वोक्तरीत्या अर्थः उच्यते। तत्र दीर्घीभावः जलूकदृष्टान्तेन उच्यते तावदेव। अत्र इदानीं देहः यः प्राप्नोति कर्मणा यः देहः प्राप्यते स एव देहो वा अथवा यः उक्तं खलु चन्द्रलोकादिकं गच्छति तत्र गन्तुं कश्चन देहः अपेक्षितः, तर्हि कः देहः? तत्र गन्तुं देहः अपेक्षितः। किञ्चित् प्रतिपादितम्। आगमनकाले अवरोहणकाले एवं यत्किमपि इत्युक्ते मध्ये कश्चन देहः स्वीकृतः आसीत्। तथा न भेदः अस्ति खलु। अवरोहणकाले एवम् आरोहणकाले भेदः भवति। तत्र अभिमानं प्राप्नोति, शरीरं प्राप्नोति इति नास्ति। आरोहणकाले तु आलम्बनमस्ति। अवरोहणकाले आलम्बनम् अपेक्षितम्। एकं शरीरम् अपेक्षितम् इति तत्परित्यज्य पुनः तत्र भेदः अस्ति तदेव। समानं शरीरं न भवति कुत्र अवरोहणसन्दर्भे। शरीरमित्युक्ते एतादृशं शरीरं तु न भवति। तत्र पर्जन्यादिषु तस्य अभिमानः भवति। तर्हि इदानीम् अस्मिन् प्रकृते कं देहं भवेत्? इदानीम् आरोहणकाले आरोहणप्रकारः नोच्यते। देहान्तरप्राप्तिसन्दर्भे लोकान्तरे वा अत्र वा इति नोक्तं। केवलं परम्परायाः दीर्घीभावः उच्यते इति। अवरोहणकाले तत्र शरीरम् अपेक्षते अथवा शरीराभिमानः कुत्रचित् अपेक्षते इत्युक्ते आरोहणकालेपि अङ्गीकर्तव्यमेव खलु। यदि आरोहणकाले नाङ्गीक्रियते अवरोहणकालेपि मास्तु। यथा गच्छति तथैव अत्रापि अवरोहति इत्यपि वक्तुं शक्यते। इदानीम् आरोहणकालेपि अभिमानः भवति। तत्र शरीरं किञ्चित् कल्पनीयम्। अवरोहणकाले शरीरं कल्पितं, यथा व्रीह्यादि आलम्बनमात्रम्, अत्र तु अभिमानः। अस्तु, तत्रापि आरोहणकालेपि आलम्बनं किञ्चित् कल्पनीयम्। आलम्बनं द्रव्यमेव।
अत्र पश्यतु सः स्थूलं शरीरम् अग्रे गृह्णीयात् इदानीम् अत्र तु गत्वा स्थूलशरीरपरिग्रहः इति नास्ति भोगार्थम् अस्य शरीरं किञ्चित् अपेक्षते तत्र भवति तत्र भवति तदपि एतादृशं स्थूलं न भवति अत्र आगत्य यत् स्वीकरिष्यति तत् स्थूलं तत्र भिन्नं शरीरं भवतु परन्तु गन्तुं वा शरीरस्य अपेक्षा नास्ति वा इति आलम्बनं वा किञ्चित् नापेक्षते वा तत्र गत्वा नूतनं शरीरं तत्र भोगानुगुणं यादृशम् अपेक्षते तादृशं गृह्णाति तत्र आलम्बनमिति एकं स्वीकृतं पुनश्च तस्य अभिमानविषयीभूतं किञ्चित् अभिमानविषयीभूतं तत्र जीवः इति उक्तमस्ति जीवः इत्युक्ते तस्य किं जीव इति व्यवहारः कदा भवति इदानीं तस्य सूक्ष्मं शरीरमस्ति सूक्ष्मं शरीरमस्ति तावदेव अलं वा इति नाम गन्तुं तावदेव अलं वा इति यथा प्रेतयोनिः इति उच्यते प्रेतः इति किमर्थं स्वीक्रियते गन्तुमेव खलु तद्वत् अत्र नापेक्षते वा प्रेत इत्यस्य कः अर्थः इदं यत् स्थूलं शरीरम् अस्ति तत् नास्ति किन्तु गमनयोग्यं किञ्चित् शरीरं तदेव उच्यते किञ्चित् अपेक्षते खलु तदेव किञ्चित् अपेक्षते खलु इदानीं तस्य कारणशरीरं सूक्ष्मशरीरं स्थूलशरीरं नष्टं सूक्ष्मशरीरमिति अस्ति तदपेक्षया किञ्चित् अधिकं शरीरम् अपेक्षते वा न वा कुतः तर्हि प्रेतशरीरमिति यदुच्यते तद् भिन्नं वा अथवा सूक्ष्मं शरीरं यदस्ति तदेव वा सूक्ष्मशरीरस्यैव गमनयोग्यता यदा प्राप्यते कदा इत्युक्ते प्रेतशरीरमिति किञ्चित् अस्ति वा अथवा स्वयमेव गच्छति वा न तस्य गरुडपुराणं यदि पश्यामः तदानीं किम् इत्युक्ते इतः गमनार्थं यत् शरीरं किञ्चित् अपेक्षते खलु तदेव चारणशरीरं सूक्ष्मशरीरं तद् अतिरिक्तं किञ्चित् कल्पितं खलु कल्पितम् इत्युक्ते पुराणेषु अस्ति न कल्पितम् इत्युक्ते तथैव प्रेत इति अतिरिक्तं स्वीकृतं तादृशम् अत्र स्वीकरणीयं खलु इति अत्र आरोहणकाले कुत्रचित् गच्छति सः अग्रे भोगार्थं यातनादेहः कश्चन लभ्यते अङ्गुष्ठमात्रपरिमाणकः तर्हि तदेव इदानीं भोगानुगुणं तु अन्यशरीरं सः प्राप्नोति अनन्तरम् आदौ तु गमनार्थं देहः अपेक्षितः इति तस्य यत् स्वकीयं सूक्ष्मशरीरमस्ति तत् न अलम् एवं तर्हि अत्रापि स्वीकरणीयं खलु इदानीं तेन तदेव खलु इदानीं प्रश्नः स एव देहः यः जलोका दृष्टान्तः कुतः इत्युक्ते इतः देहं यदा त्यजति तस्मादारभ्य अग्रिमदेहपर्यन्तं तस्य या भावना भवति खलु अग्रिमदेहप्राप्त्यनुकूला या भावना अस्ति तस्याः तावत्पर्यन्तं यः दीर्घीभावः स एव तत्र दृष्टान्तेन उच्यते तावदुक्तं तावदेव तत्र शरीरविचारः नोक्तः अग्रे इत्युक्ते कुत्र अग्रे इति कीदृशम् इदानीं स्थानं किम् इति स्थानम् इति नास्ति अग्रे यत्किमपि शरीरं प्राप्नोति तत्र एवं रीत्या प्राप्नोति किञ्चित् तावत्पर्यन्तं या भावना दीर्घीभावः कर्मानुसारं यत्किञ्चित् तत् शरीरं प्राप्नोति इदानीम् एकमेव शरीरं न प्राप्नोति खलु पुण्यं चेत् स्वर्गार्थम् एकं शरीरं प्राप्नोति अनन्तरं तत् पुण्यं समाप्तं चेत् नरकार्थम् एकं शरीरं सः प्राप्नोति तर्हि एतेषु सर्वेषु शरीरेषु सा भावना तिष्ठति इदानीं या भावना दीर्घ इति तत्र सा भावना नष्टा इदानीं देहान्तरं प्राप्तं चेत् भावनायाः कार्यं समाप्तं तत्र भावना प्राप्यते इदानीं पुनः ततः अन्यं प्राप्नोति चेत् तत्र पुनः भावना पुनः प्रश्नः आपः पुरुषवचसो भवन्ति इति तावत् श्रुत्या अवगतम् अत्र अपशब्देन इतरेषां
भूतसूक्ष्माणां कथं ग्रहणं क्रियते इति प्रश्नः। तत्र समाधानत्वेन सूत्रं त्रयात्मकत्वात् भूयस्त्वात् इति। त्रयात्मकत्वात् इत्युक्ते त्रिवृत्करणश्रुत्या इतरभूतद्वय सहितस्यैव सहितायाः एव आपः सहितस्याः एव आपः सहितानामेव अपां ग्रहणम् अत्र कर्तव्यं भवति केन? अपशब्देन। आपः पुरुषवचसो भवन्ति इत्यत्र अपशब्देन त्रयाणामपि ग्रहणं कर्तव्यम् इति। त्रिवृत्तानामेव अपम्। अनेन पञ्चानामपि ग्रहणं कर्तुं शक्यते इत्यपि अस्ति। पुनश्च त्रयात्मकत्वादित्यनेन सत्वरजस्तमो गुणानामपि ग्रहणं कृत्वा त्रिगुणात्मकत्वादपि तत्र देहान्तरप्राप्तौ केवलम् आपः पर्याप्ताः न भवन्ति, अन्ये भूतसूक्ष्माः अन्याः भूतसूक्ष्माः अपेक्षन्ते इति प्राप्तं भवति। अनन्तरं तर्हि श्रुतौ केवल अपशब्दप्रयोगः कुतः इति चेत् भूयस्त्वात् इति। इत्युक्ते अस्माकं शरीरे अपामेव भूयस्त्वात्, इतरापेक्षया भूयस्त्वात् अपशब्दप्रयोगः कृतः इति। अस्माकं शरीरे एवं शरीरबीजे एवं शरीरनिमित्तकारणे त्रिषु अपि अपामेव भूयस्त्वमस्ति। यथा देहबीजे शुक्रशोणितादौ अपां भूयस्त्वं, पुनः देहनिमित्तकारणेषु कर्मणि अग्निहोत्रादि कर्मणि अपि आहुतित्वेन यद्द्रव्यं दीयते तत्रापि अपां भूयस्त्वम् इत्युक्ते द्रवद्रव्यमेव प्रायः दीयते इत्यतः। मनुष्यशरीरे किम्? आम्, आदौ उक्तं मनुष्यशरीरे अपां भूयस्त्वात् इति। अपां भूयस्त्वं मनुष्यशरीरे अस्ति इति। तर्हि पार्थिवशरीरम् इत्यादि प्रयोगः अस्ति खलु, इत्यादि व्यवहारः अस्ति, तस्य मया तु एवं श्रुतमासीत्। पार्थिवशरीरम् इत्युक्ते पार्थिवभागः अधिकः अस्ति, पृथिवी भूयस्त्वम् अस्ति। इदानीं तर्हि व्यवहारः आख्यदृष्ट्या इति पश्यामः, पार्थिवपदार्थः अधिकः दृश्यते, किन्तु अन्तः दोहितादीनां यदि प्रमाणं पश्यामः तदानीं तस्यैव आधिक्यमिति दृश्यते। केवलं परिमाणम् उच्यते चेत् अधुनापि मोर् देन् 70% इति वदन्ति किल। आपः शास्त्रेषु अपि दृश्यते पार्थिवत्वस्य इदानीं बहिः दृश्यते अतः पार्थिवम्, अन्तः अन्यदेव अस्ति इत्युक्ते शास्त्रेण तु सम्यक् उपदिष्टं। शरीरस्य यत् कारणमस्ति अन्नं, तत्तु पार्थिवम्। अन्नविकारः अयं देहः, तस्य तु एवं कथयते चेत् अन्येपि तदेव अस्ति इति, अपां भूयस्त्वम् अस्ति इति अस्ति इति वदन्ति। तर्हि शास्त्रेषु एव पार्थिवत्वव्यवहारः कुतः इत्येव प्रश्नः भवतु, तत्र प्रश्नः नास्ति। तदेव इदानीं यत् कारणमस्ति पार्थिवं, तत् तस्य कार्यमिदम् इत्यतः पार्थिवव्यवहारः अस्ति। न, सः हेतुः पार्थिवत्वव्यवहारसाधकः भवितुं नार्हति इति उच्यते।
किमर्थमित्युक्ते अत्र यथा अपां भूयिष्ठं तत्रापि अपां भूयिष्ठम् अस्ति। तदेव अन्नस्यापि यत् कारणमस्ति तत् आपः खलु। अतः अन्नेपि अकार्यत्वमस्ति इत्यतः तथा वक्तुं शक्यते। अग्रे अधिकरणेषु तथा निरूपणमपि अस्ति। पृथिवी शब्देन भूमण्डलं स्वीकृत्य वक्तुं शक्यते पार्थिवमिति शरीरे पृथिव्याः इदं सत्यं यतोहि अन्यत्र तदेव जलीयं शरीरं जल आदित्यलोके तर्हि पार्थिवशरीरं यद्यपि पार्थिवशरीरमिति व्यवहारः अस्ति चेत् केवलं पृथिवी अंशाः तु न सन्ति, अन्येषामपि भूतानाम् अंशाः सन्ति। व्यवहारः कुतः इत्येव अपां भूयिष्ठमस्ति चेत् पार्थिवमिति व्यवहारः। पृथिवीम् उपादानमिति अत्र श्रूयते। इदानीं जलम् उपादानम् इदानीं पार्थिवं उक्तरीत्या जल इति यत् तत्त्वमस्ति अपतत्त्वमस्ति तत् अधिकमस्ति सत्यं, परन्तु व्यवहारः कुतः? पृथिव्याः लक्षणं दृश्यते इत्यतः। यदा सुवर्णे तेजस्त्वं न दृश्यते, पार्थिवभागः न्यूनश्चेदपि तत्र पृथिवीलक्षणानि दृश्यन्ते। परन्तु शास्त्रे सुवर्णं तैजसमित्येव व्यपदिश्यते खलु, अत्रापि शास्त्रेण पार्थिवमित्येव व्यपदिश्यते। यच्छरीरमपि पार्थिवमित्येव। अवयवः पार्थिवः अतः उपादानमित्यनेन अवयवं स्वीकृत्य तस्य पार्थिवं अवयवी अपि पार्थिवः। अन्नशब्दस्य पृथिवी इति व्यवहारः अस्ति। पार्थिवो धातुः भूयिष्ठो लक्ष्यते इत्यनेन पार्थिवस्य व्यवहारः। तदेव इदानीं तदेव शङ्का कृता। न च पार्थिवो धातुर्भूयिष्ठो लक्ष्यते इति अपां कथम् अत्र अपां निर्देशः इति शङ्कां कृत्वा, यद्यपि पार्थिवो धातुः भूयिष्ठो लक्ष्यते तथापि अपां निमित्तकारणः नाम सोमवृष्ट्यन्नरेतोरूपादीनां कारणानाम् अप्राधान्यं तत्र अपां प्राधान्यात् अत्र अभावः उक्तः इति शङ्कासेव कृता। पार्थिवभागस्य आधिक्यम् अङ्गीकृतम् लक्ष्यते तत्र, किन्तु अन्नशब्देन पृथिवी अपि बहुत्र परन्तु एवमस्ति चेत् अपां भूयस्त्वमिति वक्तुं न शक्यते। तदेव कारणं वक्तव्यम्। अपां भूयस्त्वम् इत्युक्ते अवयवेष्वपि अपां भूयस्त्वम् अङ्गीकृतमेव स्यात्। निरूपणं कुर्मः। कारणेष्वपि तथा क्रियते चेत् क्लेशः नास्ति। कारणेषु बाहुल्यमस्ति, कार्ये दृश्यते। तथा क्रियते चेत् क्लेशः नास्ति। अस्माकं शरीरे अपां भूयस्त्वमस्ति अतः एवमिति वक्तुं न शक्यते। न दृश्यते। इतरभूतसूक्ष्मैः सहिताः आपः पुरुषवचसो भवन्ति इति वक्तुम् अन्यत् हेत्वन्तरम् उच्यते प्राणगतेश्च इति सूत्रेण। प्राणानां गतिः श्रूयते तमुत्क्रामन्तं प्राणः अनूत्क्रामति, प्राणम् अनूत्क्रामन्तं प्राणाः इतरे प्राणाः अनूत्क्रामन्ति इति अस्य अर्थः भवति। इत्युक्ते मरणानन्तरं जीवः प्राणान् स्वीकृत्यैव गच्छति इति अर्थः। श्रुतिः तत्र इत्येवम् उक्तं वर्तते। अतः प्राणानां गतिः आश्रयमन्तरा न सम्भवति इत्यतः तत्र आश्रयत्वेन इतरभूतद्रव्य
इतरभूतसूक्ष्मैः सहिताः एव आपः पुरुषवचसो भवन्ति इति स्वीकर्तव्यं भवति इति उक्तं भवति। आश्रयमन्त्रः न भवति इत्युक्ते प्राणानाम् आश्रयः आम् भवेत् इति। आश्रयः प्राणः। स्वयं न गन्तुं प्राणस्य वायुरूपत्वमस्ति वा? वायुः इदानीं सञ्चरति खलु, तदतिरिक्तो वा एषः? केवलं वायुरूपः प्राणः उक्तो न न अत्र यथा सामान्यवायुः नास्ति प्राणः, ग्यास् सिलिण्डर् अपेक्षते किमपि आश्रयः अपेक्षते। प्राणशब्देन इन्द्रियाण्यपि उक्तानि सन्ति। तथा चेदेव प्राणम् अनुत्क्रामन्तं सर्वे प्राणा अनुत्क्रामन्ति। प्राणम् अनुत्क्रामन्तम् इत्यत्र मुख्यः प्राणः यः पञ्चवृत्त्यात्मकः। तम् अन्ये प्राणाः इत्युक्ते सर्वे प्राणाः इत्युक्ते अन्यानि सर्वाण्यपि इन्द्रियाणि। अतः केवलं वायुः न गच्छति, इन्द्रियसहितः गच्छति। मनः अपि गच्छति। तत्र प्राणशब्देन मनः अपि अस्ति गृह्यते। तर्हि इदानीं तेषां सर्वेषामपि पुनः कश्चन आश्रयः अपेक्षितः। नन्वत्र यत्रास्य पुरुषस्य मृतस्य अग्निं वागपैति वातं प्राणः इति श्रुत्या प्राणः वायौ लयं प्राप्नोति इति अर्थः लभ्यते। तर्हि अधुना श्रुतिविरोधः स्यात् किल इति चेत् इदानीं प्राणः जीवेन सह गच्छति इति अत्र उक्तं, किन्तु अन्यत्र श्रुतौ एवं श्रूयते। तर्हि अधुना विरोधः सञ्जातः इति। मरणकाले इति चेदुच्यते अग्न्यादिगतिश्रुतेरिति चेन्न भाक्तत्वात् इति। इत्युक्ते अयं भाक्तः प्रयोगः यथा यत्रास्य पुरुषस्य इत्यादि यत्रास्य पुरुषस्य इत्यादि श्रुत्या प्राणाः वायौ लयं प्राप्नुवन्ति इति भक्तप्रयोगः इति। यथा ओषधीर्लोमानि वनस्पतीन् केशाः इति श्रुतिः वर्तते। अत्रापि मरणानन्तरं लोमानि केशाश्च उत्प्लुत्य ओषधीः वनस्पतींश्च प्राप्नुवन्ति इति अर्थः लभ्यते। एतत्तु न सम्भवति। अतः यथा तत्र भाक्तः प्रयोगः तथैव तत्रापि मरणानन्तरमेव तथा भवति इति उक्तं वर्तते। मुख्यार्थः नास्ति, लक्ष्यार्थः। कः लक्ष्यार्थः? अग्निं वागप्येति इति अस्ति। तत्र कः अर्थः भवितुम्
सः अर्थः विवक्षितः अर्थः कः? प्रत्युपसंहारः खलु अभिमानिदेवताः तत्तदिन्द्रियैः प्रत्युपसंहरन्ति इति खलु अर्थः। वागप्रीति इत्युक्ते वाचः अभिमानिदेवता भवति अग्निः, तत्पूर्वकः वाचाकारः। इदानीम् उत्क्रमणसन्दर्भे सः अग्निः नाम अभिमानिदेवता या वर्तते सा तदिन्द्रियेण स्ववृत्तिम् उपसंहरति, अतः वागप्रीति इति व्यवहारः। एतावति अर्थे विलक्षणा स्वीकर्तव्या लक्ष्यते। पुनः प्रश्नः क्रियते। द्युपर्जन्यादि पंचसु अग्निषु श्रद्धादयः पंच आहुतयः प्रदर्शिताः। तत्र प्रथमा आहुतिः श्रद्धा, तस्याः तया अपामाहुतित्वं कथं स्वीक्रियते इत्युक्ते आपः पुरुषवचसो भवन्ति इति उक्तं, श्रद्धायाः पुरुषवचस्त्वं कथम् इति अधुना प्रश्नः आगच्छति। आम्, अब्रूपत्वेन पुरुषवचस्त्वं कथम् इति प्रश्ने किमासीत्? पञ्चम्यामाहुतौ आपः पुरुषवचसो कथं भवन्ति? अत्र श्रद्धा इति उक्तं। श्रद्धा इत्युक्ते प्रसिद्धः अर्थः कः? श्रद्धा मनसि प्रत्ययः, भावना खलु। तर्हि पञ्चम्यामाहुतौ आपः पुरुषवचसो भवन्ति इति उक्तमस्ति। श्रद्धा इति उक्तं खलु प्रथमा आहुतिः। तत् कथमिति पृष्टे सति तत्र सूत्रम् उच्यते। प्रथमे अश्रवणादिति चेन्न ता एव हि प्रवृत्तेः इति। इत्युक्ते प्रथमे आहुतौ श्रद्धाया अपाम् अश्रवणात् इति चेत् न ता एव हि श्रद्धाशब्देन आपः एव उच्यन्ते। कुतः इति चेत् उपपत्तेः। इत्युक्ते एकवाक्यता अन्यथा न सम्भवति। प्रश्नः कृतः वेत्थयता पञ्चम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति। उत्तरम् अधुना श्रद्धायाः विषये उच्यते चेत् यथा मानसिकप्रत्ययः इति स्वीकृत्य तदानीं प्रश्ननिरूपणाभ्याम् एकवाक्यता न सम्भवति इति तथा स्वीक्रियते इति। इत्युक्ते श्रद्धाशब्देन आपः एव स्वीक्रियन्ते अर्थः। श्रुतिप्रमाणं किमपि अस्ति वा? अस्ति। देवाः श्रद्धां जुह्वति इति। जुह्वति इति अस्ति, किन्तु श्रद्धाशब्देन अग्रहणे द्वयं प्रमाणद्वयं वर्तते। श्रद्धा वै आपः इति तैत्तिरीये, पुनश्च अपरम् एकं भावनायाः अदीर्घत्वं भवति।
शरीरान्तर संक्रमणकानि तर्हि मनसः परिमाणं किम् इति उक्तं प्रातः विचारः भावना मनसि अस्ति खलु भावना दीर्घा तावत् शरीरपर्यन्तं दीर्घा भवति किं परिमाणम् इति दीर्घा भवति इति नास्ति तावत् पर्यन्तं सा भावना भवति खलु भावना तादृशी या भवति भावना इत्युक्ते भवति भावना भवति इत्युक्ते कः कृमशरीरप्राप्त्यर्थं यादृशं कर्म उद्भूतं तत् शरीर प्राप्तिपर्यन्तं तत् शरीरानुकूला या भावना भवति सा तिष्ठति सा अर्थः तदानीं दृष्टान्तः एव न उपपद्यते दृष्टान्तः एव न उपपद्यते तदानीम् उक्तं शरीरस्य दीर्घीभावः एव तत्र स्वीकर्तव्यः इति उक्तं तृण किमपि शरीरस्य दीर्घीभावः तस्य अत्र परिवसनं भवति भावनायाः दीर्घीभावः भावनायाः इत्येव अर्थः। तर्हि सः केवलं मनसि चिन्तयति तावदेव दीर्घीभावः इति मनसः विस्तारः नास्ति विस्तारः न मनसः तावत् विस्तारः पर्यन्तं नास्ति। भवति मनसः विस्तारः नास्ति। तर्हि सः चन्द्रलोकं गच्छति इत्युक्ते इतः चन्द्रलोकपर्यन्तं मनसः विस्तारः भवति इति न भावना केवलं भावना